वागीशाद्याः सुमनसः सर्वार्थानामुपक्रमे यन्नत्वा कृतकृत्यास्युस्तन्नमामि गजाननम् विशुद्धज्ञानदेहाय त्रिवेदी दिव्यचक्षुषे श्रेयः प्राप्तिनिमित्ताय नमः सोमार्धधारिणे श्रीगुरुभ्यो नमः। सम्मान्याः आचार्याः त्रिपाठी महाभागाः अन्ये च समवेताः शोधविद्वांसः भवद्भ्यः सर्वेभ्योऽपि मत्पक्षतः स्वागतं व्याहृत्य प्रदत्तं मदीयं कर्म अनुतिष्ठामि। अद्य अस्मिन् सत्रे मीमांसा शास्त्रे प्रतिपादितः अतिदेश विचारः, मीमांसा शास्त्रीयः अतिदेशः मया निरूप्यते। भवन्तः जानन्ति मीमांसा शास्त्रे 12 अध्यायाः वर्तन्ते। तेषु 12 अध्यायेषु विभिन्नाः विषयाः निरूपिताः, परन्तु योऽयम् अतिदेशः 2 अध्यायाभ्यां प्रदर्शितः। सप्तमाध्यायः सामान्यातिदेशः इति सामान्यातिदेशं निरूपयति। अष्टमाध्यायः अथवा अष्टमे अध्याये विशेषातिदेशः निरूप्यते। एवं अतिदेशः 2 अध्यायाभ्यां व्याख्यातः। किम् अस्य अतिदेशस्य निरूपणे का प्रसक्तिः इति तु जिज्ञासा सर्वेषां जायते एव। 12 अध्यायानाम् इत्थं व्यवस्था परिकल्पिता आचार्यैः। आदिमाः 6 अध्यायाः उपदेशपराः उपदेशषट्कम् इति प्रसिद्धिं गताः। उपरिष्टात् 6 अध्यायाः अतिदेश विषयपराः अतिदेशषट्कम् इति प्रसिद्धिम् अवाप्ताः। अयं यः अतिदेशः अथवा इदं यत् अतिदेशषट्कम् आदौ उपदेशाः प्रकीर्तिताः, उपदेशाः निरूपिताः। उपदेशम् उपजीव्य अतिदेशः प्रवर्तते इति अतिदेशः पश्चात् निरूपितः। तस्मात् अनयोः अतिदेश उपदेशयोः पूर्वोत्तरभावः एवम् उपपादितः। उपदेशम् उपजीव्य अतिदेशः प्रवृत्तः इत्यस्मात् कारणात् उपजीव्य उपजीवकभावः तत्र सम्बन्धः। तर्हि एतादृशस्य अतिदेशस्य किं स्वरूपं, तेषां कथम् अत्र निरूपणं, तेषां भेदाः अथवा तस्य के भेदाः इति विचाराः अस्माभिः कर्तव्याः। यदा चोदनालक्षणो अर्थो धर्मः इति धर्मलक्षणं प्रतिपादितं तदानीं तत्र इदमपि प्रदर्शितम् 31 अलौकिकप्रमाणगम्यो धर्मः। अयं धर्मः प्रत्यक्षादि लौकिकप्रमाणेन अगम्यः, चोदनादि अलौकिकप्रमाणगम्यः। तादृशानि अलौकिकप्रमाणानि 31 भवन्ति इति 31 अलौकिकप्रमाणसमधिगम्यो धर्मः इति तत्र धर्मे प्रमाणानि प्रदर्शितानि। तत्र अयम् अतिदेशोऽपि अन्यतमः भवति। तर्हि उपदेशः कः, तम् उपजीव्य अतिदेशः कथं प्रवृत्तः इति विचारः कर्तव्यः। कः उपदेशः? चोदना चोपदेशश्च विधिश्चैकार्थवाचिनः इति चोदनालक्षणो अर्थो धर्मः इति सूत्र
अर्थ निरूपण प्रसंगे अस्माभिः चोदना शब्दस्य उपदेशः इति अर्थोपि तस्य अस्माभिः दृष्टः। चोदना चोपदेशश्च विधिश्चैकार्थवाचिनः। परन्तु तत्र विध्यपनपर्यायः भवति चोदना पदार्थः, उपदेश पर्यायवाची भवति चोदना इति पदम्। परन्तु विशिष्य तस्य यदा अस्माभिः विचारः क्रियते तदानीम् अयं भवति उपदेशः। भाष्यकाराः अपि वदन्ति विशिष्टस्य शब्दस्य उच्चारणम् उपदेशः। उपदेशाः व्यामोहादपि भवन्ति। तत्र चोदना लक्षणोऽर्थो धर्मः इति सूत्रार्थ विवरण प्रसंगे चोदनावाक्यमेव कुतः प्रमाणम्, पौरुषेयं वचनं कुतो न प्रमाणम्, उपदेशः समानः इति चेत् तदानीम् उपदेशाः व्यामोहादपि भवन्ति। यथा नद्यास्तीरे पञ्चफलानि सन्ति इति प्रसङ्गस्तत्र प्रदर्शितः। तदानीम् उपदेशो नाम तादृशः अत्र न अभिप्रेतः। उपदेशो नाम विशिष्टस्य शब्दस्य उच्चारणं स तु वेद एव। इति उच्चारणपरम्परायाम् अस्माभिः केवलं वेद एक एव अस्माभिः प्राप्यते। इतरेषां प्राप्तिः उच्चारणमुखेनैव भवेदिति नास्ति नियमः। अस्माभिः तस्मादेव स्वाध्यायोऽध्येतव्यः इत्यत्र स्वाध्यायपदार्थः यदा अस्माभिः व्याख्यातः तदानीम् अध्ययनं नाम किम् इति विचारे कृते गुरुमुखोच्चारणपूर्वक शिष्य अनुच्चारणम् इति अध्ययनपदार्थः तत्र अस्माभिः दृष्टः। वाक्यानि उच्चारणपुरस्सरमेव अस्माभिर्ग्राह्यानि इति न नियमः। गुरुः यथा उच्चारयति तथैव तानि वाक्यानि अस्माभिः ग्राह्यानि इति नियमः नास्ति। अन्यथा नाम उपायान्तरेणापि तानि स्वीकर्तुं शक्यन्ते, दोषः नास्ति। परन्तु वेदाध्ययनं यदा अस्माभिः क्रियते तदानीं सा आनुपूर्वी अस्माभिः परिरक्षणीया भवति। इषेत्वोर्जेत्वा वायवस्थो वायवस्थदेवो वत्सविता इत्यादिषु या आनुपूर्वी भवति सा आनुपूर्वी केवलम् अध्ययनसमधिगम्या भवति। तत्र उदात्तानुदात्तानि स्वराः भवन्ति। ते स्वराः स्वप्रयत्नेन अधिगन्तुं न शक्यन्ते। तस्मादेव तत्र गुरुमुखात् तानि पदानि तानि वाक्यानि च यदा अस्माभिः श्रूयन्ते तानि तथैव अस्माभिः ग्रहीतुं शक्यन्ते इति कृत्वा अत्यन्तं महत्त्वपूर्णं स्थानं भवति अध्ययनस्य। तदध्ययनं केवलं वेदाध्ययन एव भवति इति कृत्वा विशिष्टस्य शब्दस्य उच्चारणं तच्च उच्चारणं गुरुमुखात् समधिगन्तव्यम् इति तत्र अस्माभिः दृष्टम्। अत एव सः उपदेशः इति कथ्यते। तर्हि उपदेशः किं करोति? अतिदेश उपदेशयोर्मध्ये वैलक्षण्यं किम् इति किञ्चित् अस्माभिः अवलोकनीयम्। तत्र प्रमाणाद्यधिकारान्तैः उपदेशे निरूपिते अतिदेशः तत्सापेक्षः इति ततः उत्तरवर्ती भवति अतिदेशः। प्रथमाध्यायादारभ्य षष्ठाध्यायपर्यन्तं ये च पदार्थाः उपस्थिताः ते च पदार्थाः उपदेशात् प्राप्ताः। प्रमाणाद्यधिकारान्तैः प्रमाणाध्यायः प्रथमाध्यायः अधिकाराध्यायः षष्ठाध्यायः इति कृत्वा एतेषु षट्सु अध्यायेषु निरूपिताः पदार्थाः उपदेशपराः, उपदेशेन प्राप्ताः। तस्मात् ते पदार्थाः यदा अस्माभिः सम्यक्
आकलिताः स्युः सम्यक् ज्ञाताः स्युः तदानीमेव तम उपदेशम् उपजीव्य यश्च अतिदेशः प्रवर्तते अतिदेशविचारः तदानीमेव भवितुमर्हति यदा उपदेशज्ञानं तेन प्राप्तं स्यात्। तदर्थमेव अस्माभिः उपदेशः भिन्नः अतिदेशः भिन्नः इति अयम् अर्थः स्फुटः ज्ञातव्यः। तस्मादेव उत्तरषट्कम् उपदेशषट्कम् आद्यं षट्कम् क्षम्यताम् आद्यं षट्कम् उपदेशषट्कम् उत्तरषट्कम् अतिदेशषट्कम् इति व्यपदेशोऽपि उपपद्यते। तर्हि अत्र उपदेशपदार्थः कः अतिदेशपदार्थः कः इति तयोर्लक्षणम् इदानीम् अवगच्छामः। तत्र उपदेशो नाम यत्र अपेक्षितस्य अर्थजातस्य प्रतिपादकः ग्रन्थसन्दर्भः साक्षात् पठ्यते सः उपदेशः। कर्मानुष्ठानार्थं प्रवृत्ताः खलु वयम्। इदं शास्त्रमपि वेदोक्त कर्मानुष्ठान विवेचनार्थं प्रवृत्तं खलु। तस्मात् वेदानुष्ठानार्थं ये च पदार्थाः अपेक्षिताः भवन्ति यश्च विचारः यच्च ज्ञानमपेक्षितं भवति तादृश ज्ञानावाप्तये तादृश ज्ञानप्राप्त्यर्थं ये च पदार्थाः यश्च ग्रन्थसन्दर्भः यत्र प्रतिपाद्यते सः भवति उपदेशः। अपेक्षितस्य अर्थजातस्य प्रतिपादकः ग्रन्थसन्दर्भः उपदेशः इति कथ्यते। ततः भिन्नः भवति अतिदेशः। कः अतिदेशः? अतिदेशस्य लक्षणं पूर्वाचार्यैः प्रदर्शितम्। अन्यत्रैव प्रणीतायाः कृत्सनायाः धर्मसन्ततेः अन्यत्र कार्यतः प्राप्तिः अतिदेशो सोतिदेश इति स्मृतः इति। सोतिदेश इति स्मृतः। एवं लक्षणान्तरमप्यस्ति प्राकृतात् कर्मणो यस्मात् तत्समानेषु कर्मसु धर्मोपदेशो येन स्यात् सोतिदेश इति स्मृतः। प्राकृतात् कर्मणो यस्मात् तत्समानेषु च कर्मसु धर्मोपदेशो येन स्यात् सोतिदेश इति स्मृतः इति। अत्र यल्लक्षणं प्रदर्शितम् अतिदेशस्य तत्र प्राकृतं कर्म एवं वैकृतं कर्म इति कर्मणः द्वौ भेदौ प्रदर्शितम्। कर्मणः विभिन्नानि अवान्तर रूपाणि अस्माभिः तत्र अवलोक्यन्ते। परन्तु इदानीं प्रकृति विकृतिः इति कश्चन अवान्तर भेदः अत्र अस्माभिरवलोक्यते। प्राकृतात् कर्मणो यस्मात् तत्समानेषु च कर्मसु इति लक्षणं यदा अस्माभिरवलोक्यते तत्र प्रकृतिः एवं विकृतिः इति द्वौ भेदौ अवलोक्येते। का प्रकृतिः का विकृतिः इति विचारः कर्तव्यः। अतिदेशार्थम् इदं ज्ञानम् अपेक्षितम्। पूर्वमस्माभिः प्रकृतिवद् विकृतिः कर्तव्या इति कश्चन न्यायः अपि अवलोकितः। तं न्यायम् आश्रित्यैव अत्र अस्माभिः विचाराः इदानीं प्रस्तोष्यन्ते। यदा अस्माभिः प्रकृतिः इति किञ्चित् स्थानम् अवलोक्यते विकृतिः इति किञ्चित् अवलोक्यते तयोर्भेदः नाम्ना तु स्फुटः परन्तु लक्षणमपि अस्माभिः ज्ञातव्यं भवति। का नाम प्रकृतिः? यत्र सर्वेषाम् अंगानाम् उपदेशः सा प्रकृतिः यत्र कतिपयानाम् अंगानाम् उपदेशः सा विकृतिः इति कथ्यते। प्रकृतिविकृत्योः इदं लक्षणम्। यत्र अपेक्षितानां सर्वेषाम् अंगानाम् उपदेशः सा भवति प्रकृतिः। सर्वेषाम् अंगानाम् उपदेशः यत्र नास्ति
केषाञ्चन कतिपयानामेव अंगानाम् उपदेशः यत्र भवति सा कथ्यते विकृतिः इति। अत्र अस्ति कश्चन नियमः प्रकृतिवद् विकृतिः कर्तव्या इति। अयम् एकः नियमः। प्रकृत्यनुष्ठानं यथा क्रियते तथैव अनुष्ठानं विकृतेरपि स्यात् इति तस्य आशयः न्यायस्य। प्रकृतिवद् विकृतिः कर्तव्या इति न्यायस्य अयम् आशयः। प्रकृत्यनुष्ठानं यथा क्रियते विकृत्यनुष्ठानमपि तथैव स्यात्। किमर्थम् एवं प्रकृतिविकृत्योः अंगानाम् उपदेश भेदेपि अनुष्ठानं कुतः समानरीत्या स्यात् इति तु आशंका भवति। एतदर्थमेव उच्यते प्रधानः अंगानुष्ठानेन यद् पूर्वं जायते तादृश अंगानुष्ठानजन्य अपूर्व सहकृत अनुष्ठानमात्रेणापि अभीप्सितं फलं विजायते। केवलं अंग उपकृत प्रधान एव तादृशं फलं जनयितुं क्षमः इति अस्माभिः पूर्वं बहु एतद्वा अंगानाम् अपेक्षा भवत्येव। अंगानुष्ठानस्य अपेक्षा भवति। यदा अंगानुष्ठानस्य अपेक्षा भवति तदानीं ये च तत्र अपेक्षिताः पदार्थाः कर्तव्यताकांक्षा शान्ता भवति। एतादृश उपदिष्टानाम् अंगानाम् अनुष्ठानेन इति कर्तव्यताकांक्षायाः शान्तता उपशमनं प्रकृतौ दृष्टम्। कुतः प्रकृतौ दृष्टम्? सर्वेषाम् अंगानां तत्र उपदेशः अस्ति इति कृत्वा यदा तान्यङ्गानि अनुष्ठीयन्ते अनुष्ठितेषु अंगेषु आकांक्षायाः शान्तत्वात् इदानीं कर्तव्यताकांक्षा शान्ता भवति। इति कर्तव्यताकांक्षायां करणत्वेन अन्वयः उपपद्यते। दर्शपूर्णमासाभ्यां स्वर्गकामो यजेते इति वाक्यं यदा अस्माभिः स्वीकृत्य विचारः क्रियते प्रयाजादिविद उपकृताभ्यां दर्शपूर्णमासाभ्यां स्वर्गं भावयेत् इति वाक्यार्थः अस्माभिः उपस्थाप्यते। इयं भवति प्रकृतिः। प्रकृतौ तु अपेक्षितानि सर्वाण्यपि अंगानि अपेक्षितानां सर्वेषामपि अंगानाम् उपदेशस्य सत्वात् स च उपदेशस्तु भवति। परन्तु या च विकृतिः भवति प्रकृतिवद् विकृतिः कर्तव्या इति सा विकृतिः सर्वेषाम् अंगानाम् अनुष्ठाने असमर्था भवति। तत्र उपदेशाभावात्। इदानीं प्रकृतिवद् विकृतिः कर्तव्या इति शास्त्रं तु तथैव तिष्ठति। तदानीं किं कर्तव्यम् इति जिज्ञासायां तत्र अतिदेशः अस्माभिः स्वीक्रियते। कः अतिदेशः? अतएव इदानीम् अतिदेशस्य लक्षणम् अत्र समन्वयति। प्राकृतात् कर्मणो यस्मात् तत् समानेषु च कर्मसु धर्मोपदेशो येन स्यात् सोतिदेश इति स्मृतः। प्राकृतात् कर्मणः अत्र भवति प्राकृतं कर्म प्रकृतिर्भवति दर्शपूर्णमासेष्टिः। दर्शपूर्णमासाभ्यां स्वर्गकामो यजेत इति वाक्येन विहितं यत् कर्म इदं कर्म प्राकृतं कर्म इयं प्रकृतिः इत्युच्यते। प्रकृतिनिर्णयस्तु अस्माभिः कर्तुं शक्यते सर्वेषाम् अंगानां तत्र उपदेशस्य सत्वात्। इयं प्रकृतिः इत्युच्यते। प्रकृतिलक्षणं तु तत्र संघटते। तस्मात् दर्शपूर्णमासयागः प्रकृतियागः इति कथ्यते। स च यागः सर्वेषाम् अंगानाम् उपदेशैः विशिष्टः भवति। तस्मात् इदानीं दर्शपूर्णमास अवगतः ततः धर्माणाम् अतिदेशस्तु अन्यत्र भवितुम् अर्हति। अस्ति काचन विकृतिः सौर्यं चरुं निर्वपेत् ब्रह्मवर्चसकामः इति काचन इष्टिः तत्र श्रूयते अस्माभिः। परन्तु सा इष्टिः सर्वैः अंगैः सम्मलिता नास्ति।
यदा अंगानाम् अनुष्ठान अपेक्षा भवति इति कर्तव्यताकांक्षा भवति तदानीम् एव तत्र अनुष्ठानं भवितुमर्हति अपेक्षितानां सर्वेषामपि अंगानाम् अनुष्ठानं भवितुं नार्हति तत्र उपदेशस्य अभावात्। तदानीं किं क्रियते अयं न्यायः अस्माभिः स्वीक्रियते प्रकृतिवद् विकृतिः कर्तव्या इति। अत्र प्रकृतिवद् विकृतिः कर्तव्या इति यदा न्यायः अस्माभिः स्वीकृत्य विचारः क्रियते तदानीम् इयमेव प्रकृतिः इयमेव विकृतिः इति निश्चयः कथं भवितुमर्हति इति विचारोऽपि तत्र स्थानम् आवहति। अयं विचारः अष्टमाध्याये क्रियते विशेषातिदेशप्रसङ्गे। तस्मात् अतिदेशः द्वाभ्याम् अध्यायाभ्यां निरूपितः इति आदावेव मया उक्तम्। सामान्यतः अतिदेशः सप्तमाध्याये विशेषातिदेशः अष्टमाध्याये निरूप्यते। अतिदेशस्य लक्षणं यदा अस्माभिः प्रोक्तं प्राकृतात् कर्मणो यस्मात् तत् समानेषु च कर्मसु इति। तत् समानेषु कर्मसु इति यदा उच्यते तदानीं सादृश्यम् अपेक्षते। प्राकृतात् कर्मणो यस्मात् तत् समानेषु कर्मसु इत्यनेन सादृश्यम् अपेक्षितं भवति। यस्मात् कस्माचित् प्रकृतिकर्मणः यस्मिन् कस्मिंचित् विकृतिकर्मणि अतिदेशाः अंगानां भवितुं नार्हन्ति तदपि अनुसन्धेयमस्ति निश्चेतव्यमस्ति अपेक्षितम्। अत एव शौर्यं चरुं निर्वपेत् ब्रह्मवर्चसकामः इति या इष्टिः यत् कर्म विहितमस्ति तस्मिन् कर्मणि इतः धर्माः अतिदिश्यन्ते। एव यदा अस्य परिष्कारः क्रियते लक्षणस्य यः पदार्थः यादृश उपकारद्वारा यदङ्गत्वेन अवधारितः तस्य पदार्थस्य तादृश उपकारद्वारा तदन्यता बोधकं प्रमाणम् इति तत्र क्रियते। अत्र यदि लक्षणस्य समन्वयं कुर्मः वस्तुतः भाष्यकारास्तावत् कर्म स्वरूपमात्र निरूपणं तम् अतीत्य अन्यत्र तेषां देशो येन भवति सः अतिदेश इति अतिदेशलक्षणं कथयन्ति। परन्तु यदा अस्माभिः खण्डदेवाचार्यस्य लक्षणम् अवलोक्यते तदानीम् इत्थं ते अभिप्रयन्ति यः पदार्थः यादृश उपकारद्वारा यदङ्गत्वेन अवधारितः तस्य पदार्थस्य तत्सम्बन्धित्वेन रूपेण तादृश उपकारद्वारा एव अन्याङ्गताबोधकं प्रमाणम् इति अस्य लक्षणसमन्वयः दर्शपूर्णमासयागम् एवं शौर्यं चरुं निरूपेत् ब्रह्मवर्चसकामः इति शौर्येष्टं स्वीकृत्य अस्माभिः उपपादयितुं शक्यते। इदम् अंगम अथवा अयं अंगयागः भवति प्रयाजादिः। प्रयाजादिस्तु अत्र उपदिष्टः। दर्शपूर्णमास प्रकरणे प्रयाजादयः उपदिष्टाः। तेषाम् इदानीम् आकांक्षा भवति शौर्येष्टौ। शौर्येष्टौ तु तेषाम् उपदेशः नास्ति परन्तु आकांक्षा अस्ति इति कर्तव्यताकांक्षा यदा अस्माभिः भावनायां स्वीक्रियते इति कर्तव्यताकांक्षायां प्रकृतौ प्रयाजादीनां कथं भावाकांक्षायाम् अन्वयवद्विकृतिः कर्तव्या इति शास्त्रम् आश्रित्य अस्माभिः विकृतौ अपि तस्य लक्षणस्य समन्वयः कर्तव्यश्चेत् ते च न प्राप्ताः न उपदिष्टाः। अतः किं क्रियते अस्माभिः प्रकृतितः तानि अंगानि स्वीक्रियन्ते। अत एव यः पदार्थः यादृश उपकारद्वारा इदानीं प्रयाजादि पदार्थः अत्र यः पदार्थः इत्यनेन प्रयाजादि पदार्थः स्वीकर्तव्यः। यः पदार्थः प्रयाजादि पदार्थः यादृश उपकारद्वारा तत्र आरादुपकारकाः भवन्ति प्रयाजादयः। तत्र आरादुपकारकाणि सन्निपत्योपकारकाणि इति तयोर्भेदः
विनियोगविधेः समनन्तरं तत्र प्रदर्शितः कानिचन आरागोपकारकाणि भवन्ति, कानिचन सन्निपत्योपकारकाणि भवन्ति इति अपूर्वोद्देशेन विधीयमानं कर्म आरागोपकारकम् इति तत्र प्रदर्शितम्। अतः एतानि प्रयाजादि कर्माणि, प्रयाजाद्यङ्गानि, प्रयाजादि यागाः आरागोपकारकाः भवन्ति इति कृत्वा तत्र अदृष्टं जनयन्ति इति कृत्वा यः पदार्थः प्रयाजादि पदार्थः यादृश उपकारद्वारा अदृष्टोपकारद्वारा यदङ्गत्वेन अवधारितः दर्शपूर्णमासाङ्गत्वेन अवधारितः तस्य पदार्थस्य अर्थात् प्रयाजादि पदार्थस्य तत्सम्बन्धित्वेन रूपेण अर्थात् प्रयाजादीनां दर्शपूर्णमास सम्बन्धित्वेन रूपेण द्वारा यः उपकारः प्रयाजादिषु तैः कृतः अर्थात् अपूर्वोत्पत्तिरूप उपकारः स एव उपकारः तत्सम्बन्धित्वेन रूपेण विकृतो अर्थात् सौर्यादिषु क्रियते कर्तव्यः इति तादृश उपकारद्वारैव अन्याङ्गता बोधकं प्रमाणम्। प्रकृतौ तु दर्शपूर्णमासाङ्गं भवति, विकृतौ तु सौर्याङ्गं भवति इति कृत्वा अतिदेशः अत्र स्वीकृतः। अतः एतादृश अतिदेशः अपेक्षितानाम् अङ्गजातानाम् उपस्थितिं जनयति, अङ्गानाम् उपस्थितिं करोति। तेन किं भवति? अपेक्षितानाम् अङ्गानां यदा आकाङ्क्षा भवति, यदा तान्यङ्गानि उपस्थितानि भवन्ति, उपस्थितानाम् अङ्गानां यदा अनुष्ठानं भवति, यदा अनुष्ठानं जायते ततः परमेव उपस्थिता आकाङ्क्षा शान्ता भवति। यदा आकाङ्क्षा शान्ता भवति तदानीम् अङ्गप्रधानयोः एकवाक्यता सिद्ध्यति। यदा अङ्गप्रधानयोः एकवाक्यता सिद्ध्यति तदानीमेव अङ्गोपकार सहितः प्रधानः फलभावनायां करणत्वेन अन्वयं प्राप्तुं शक्नोति। तदानीमेव अंशत्रयोपेता भावना शान्ता भवति। तस्मात् यथा साध्यत्वेन अन्वयः साधनत्वेन यस्य अन्वयः तथैव त्वेन अन्वयसम्पादनार्थं विकृतिषु अङ्गानाम् अनुपदेशे सत्यपि अतिदेशद्वारा तान्यङ्गानि प्राप्तव्यानि भवन्ति। तादृशम् अङ्गप्रापकम् अङ्गग्राहकं प्रमाणं भवति। तस्मात् अयम् अतिदेशः कर्मानुष्ठानार्थं साङ्पेक्षितः भवति। अतः अतिदेशः एतादृशम् अनुष्ठानोपयोगी अंगकलापं समर्पयति इति कृत्वा अलौकिके धर्मे, धर्मो नाम वेदार्थः, तादृश अलौकिके धर्मे अयम् अतिदेशः अलौकिकं प्रमाणं भवति। तर्हि एतादृशस्य अतिदेशस्य भेदः अपि अस्माभिर्ज्ञातव्यः। प्रत्यक्षवचनातिदेशः नामातिदेशः चोदनालिङ्गानुमितवचनातिदेशः इति तस्य त्रैविध्यम् अवलोक्यते। प्रत्यक्षवचनातिदेशः नामातिदेशः, नाम्नापि अतिदेशः भवति, एवं चोदनालिङ्गानुमितवचनातिदेशोऽपि भवति। तत्र प्रत्यक्षवचनातिदेशस्तु तिरच्छेनेन इति प्रत्यक्षवचनेनैव इषुः शेनः वज्रः इति बहवः यागाः सन्ति। वस्तुतः अतिदेश विचारस्तु अत्यन्तं प्रक्रियाभूयिष्ठः भवति। श्रौतप्रक्रिया यदा अस्माभिर्ज्ञायते तदानीमेव एतेषामपि अतिदेशानाम् अथवा अतिदेशप्रकाराणां सञ्चारक्रमः ज्ञातुं शक्यते। तस्मात् उपदेशषट्कम् अत्यन्तं विचार भूयिष्ठं भवति, अतिदेशषट्कम् अनुष्ठानभूयिष्ठं भवति। तस्मात् श्रौतप्रक्रियाः अत्र अस्माभिः ज्ञातव्याः। अतः यदा कर्मानुष्ठानम् अस्माभिः क्रियते
तदानीं इषुष्येन नामानौ द्वौ आभिचारिकौ एकाहौ ज्योतिष्टोम विकारौ यागौ ज्योतिष्टोम विकारः एतौ कथं भवतः इत्यपि तत्र अतिदेशादेव अवगम्यते अस्माभिः। प्रकृतिविकृतिनिर्णयः यदा क्रियते विशेषातिदेश संदर्भे इमे सर्वेपि विषयाः तत्र प्रस्तूयन्ते। इमौ ज्योतिष्टोम विकारौ एव कुतो भवेताम्, कुतः अन्यस्य प्रधानकर्मणः कुतः न भवेताम् इत्यादयः विचाराः भवन्ति। तत्र प्रकृतिविकृतिविचारः यदा अस्माभिः उपस्थापितः सामान्यतः का प्रकृतिः का विकृतिः इति विचारोपि तत्र उपस्थितः। एवं प्रायः शास्त्रकारैरेव तत्र निर्दिष्टः सर्वेषाम् इष्टीनां प्रकृतिः दर्शपूर्णमासेष्टिः, सर्वेषां यागानां प्रकृतिः ज्योतिष्टोमः, सर्वेषां पशुयागानां प्रकृतिः अग्निशोमीय पशुयागः, सर्वेषां व्रतानां प्रकृतिः एकादशी व्रतम्। मीमांसा रसपल्वलम् इति एकः ग्रन्थः गंगानाथ झा परिसरेणैव आविष्कृतः। तत्र एतादृश प्रकृतिविकृतिविचाराः बहु उल्लिखिताः सन्ति। सर्वेषां श्राद्धानां प्रकृतिः किं पार्वणश्राद्धं वा इति किञ्चिदस्ति। एवं प्रकृतिविकृतिविचाराः तत्र बहवः उपस्थापिताः तस्मिन् ग्रन्थे। इमे बहवः विचाराः अवश्यम् अस्माभिः अध्येतुं योग्याः सन्ति। सर्वेषां यागानां प्रकृतिः भवति ज्योतिष्टोमः। तस्मात् इषुषेण नाम द्वायुमौ आभिचारिकौ यौ एकाहौ तत्र ज्योतिष्टोम कर्मणः अंगानाम् अतिदेशः भवति। तयोः उभयोरपि चोदकेनैव ज्योतिष्टोम धर्माः प्राप्ताः। तत्र इषौ समानम् इतरत् शेनेन इति वचनं श्रुतम्। तत्र इषुयागे समानमितरत् शेनेन इति एकं वाक्यं श्रुतम्। अत्र इतरशब्दः किं गृह्णाति, इतरशब्देन कः अर्थः ग्राह्यः इति विचारः उपस्थितः। यदा इतरशब्दः पूर्वोक्तातिरिक्त तत्सदृशसन्निहितवाची इति निर्णयः क्रियते, यतोहि इतरत् इत्यनेन पूर्व भिन्नः अर्थः एव तत्र उपस्थितः भवति बुद्धौ। अस्माभिः लोकेपि अयम् अर्थः दृष्टः। चैत्रमैत्रयोः कंबलकौशेये देये, चैत्रमैत्रयोः कंबलकौशेये देये इतरत् इति यदा प्रयोगः क्रियते इतरद् विष्णुमित्राय इति स्वीक्रियताम्। चैत्रमैत्रयोः कंबलकौशेये देये इतरद् विष्णुमित्राय इति यदा वाक्यं प्रयुज्यते पूर्वोक्त सदृश सन्निहित वस्त्रादिरेव इतरत् शब्देन प्रतीयते। इतरद् विष्णुमित्रा इत्यनेन किं घटः इति तु तत्र किं सान्दर्भिकः अर्थः न भवति। इतरशब्देन तादृश वस्त्रविशेष एव तत्र गृह्यते, ग्राह्यो भवति। अत एव सन्निहितानां प्राकृतानां पूर्वोक्तैः अप्राकृतैः सादृश्य असंभवात्। अप्राकृतानां तु सादृश्यं न संभवति। शेनवैशेषिक धर्माणाम् अप्राकृतत्वेन सादृश्य संभवे असन्निहिततया सादृश्य सन्निहितत्वयोरेव इतरत् शब्देन तत्र गृह्यते। एतत्तु प्रत्यक्षवचनातिदेशः इति कथ्यते। एवं नामादिदेशोऽपि कवतेषु रथन्तरं गायति यत्र नामसादृशः गृह्यते। कवतेषु रथन्तरं गायति इत्यादि वाक्यं कवतेषु
एतानि सामानि भवन्ति, अतएव अत्यन्तं प्रक्रिया भूयिष्ठं भवति इदं प्रकरणं। किं किं तत्र अनुष्ठेयमिति अनुष्ठानज्ञानं यदा भवति तदानीमेव तत्र प्रक्रिया अस्माभिः अवगन्तुं शक्यते। तस्मात् यदा गानं क्रियते, कवतीषु रथन्तरं गायताम् इति यदा तत्र गानस्य उपस्थितिः भवति, तदानीं रथन्तरादिशब्दाः ऋग्वाचिनः उत गीतिविशेषवाचिनः इति सन्देहः भवति। लोकेपि रथन्तरं गायताम् यदा उच्यते तदानीं काञ्चन ऋचम् आश्रित्य तत्र रथन्तराख्यं साम गीयते। तदानीं किम् इदं रथन्तरपदं, किं ऋग्वाची अथवा इमे रथन्तरादिशब्दाः किं ऋग्वाचिनः अथवा गीति विशेषवाचिनो वा इति सन्देहः तत्र भवति। गीतिविशिष्टायां ऋच्येव रथन्तरादिशब्दानां प्रयोगात् तद्वाचित्वमेव अत्र आवश्यकम्। ततश्च यदा ऋचि ऋगन्तरादि अतिदेशसम्भवात् कवती शब्देन कवती कार्यम् अर्थप्रकाशनं तत्र लक्षणीयं भवति। यतोहि एतादृश नाम सादृश्यात् तत्र अतिदेशः अस्माभिः क्रियते। तदानीं तदुद्देशेन अर्थात् कवती कार्यरूप अर्थप्रकाशनं लक्ष्यीकृत्य यद् उपस्थितं तादृश उपस्थितं तदुद्देशेन रथन्तरशब्दवाच्यायाः तत्र विधानं भवतु इति यदि तत्र आशङ्क्यते तदानीं गीतिविशेषे एव रथन्तरशब्दः प्रसिद्धः अथवा रथन्तरशब्दस्य विशेषे एव। वस्तुतः रथन्तरादिपदस्य शक्तिः गीतिविशिष्टे रुचि स्यात्, परन्तु तत्र तथा नार्थः। तथा यदा स्वीक्रियते तदा गौरवं भवति। तत् आकृत्यधिकरणन्यायेन, वस्तुतः आकृत्यधिकरणसन्दर्भे किं जातौ शक्तिः व्यक्तौ शक्तिः उत जातिविशिष्ट व्यक्तौ शक्तिः इति तत्र त्रिधा संशयम् उद्भाव्य मीमांसकानां तु शक्तिः जातावेव शक्तिः, शब्दसामर्थ्यं जातावेव इत्यङ्गीकृतं। तस्य उपयोगः रथन्तरादिशब्देषु अस्माभिः अवलोक्यते। गानं यदि स्वीक्रियते तदानीं गौरवात् यथा गोत्वादिवाचक गवादिपदात् व्यक्तेरेव लाभसम्भवात् गौरवं प्रदर्शितं। तस्मात् व्यक्तिमेवाकृतिं प्राहुः जातिमेवाकृतिं प्राहुः व्यक्तिराक्रियते या इत्यनेन जातादेव शक्तिः इति लघुभूत अर्थ सिद्धौ गुरुभूतार्थः किमर्थम् अभ्युपगन्तव्यः इति तत्र सिद्धान्तवेलायां प्रदर्शितं। तद्वदत्रापि लाघवात् कवतीषु रथन्तरं गायति इति यदा अस्माभिः पर्यालोचना क्रियते, अर्थः पर्यालोच्यते, तदानीम् अभिवत्याम् उत्पन्नः गीतिविशेषः कवतीषु कार्यः इति केवलं गीतस्यैव गीतिविशेषस्यैव तत्र अतिदेशः क्रियते। एतत् कथं नामातिदेश सादृश्यात्। तत्र अभिवतीति कयानश्चित्र आबोधूति इति मन्त्राः उच्यन्ते। कवत्यः इति कयानश्चित्र आबोधूति वृतसखा कयाशिष्टया वृता इति मन्त्राः भवन्ति, ऋचः भवन्ति। तेषां मन्त्राणां तासां ऋचां समूहः भवति, तेषां संज्ञा भवति, ताः कवत्यः इति कथ्यन्ते।
एतादृशाः बहवः मन्त्राः तेषां संज्ञा भवति, तत्र तत्तत् पदघटित सामर्थ्यादेव ते ते मन्त्राः इति ते अवलोक्यन्ते। एवं तेषु कवतेषु रथन्तरं गायति इति तस्याः अतिदेशः कवतेषु क्रियते, नामातिदेशस्य इदम् उदाहरणं भवति। एवं प्रसिद्धम् उदाहरणं भवति मासमग्निहोत्रं जुहोति इति एकम् अग्निहोत्रं कर्म तत्र विहितमस्ति। कुण्डपायिनाम् अयनम् इति एकं प्रकरणं तत्र इदं श्रूयते मासमग्निहोत्रं जुहोति इति। तत्र अयम् अग्निहोत्र शब्दः मासम् अग्निहोत्रं जुहोति इत्यत्र अग्निहोत्रम् इति यत् पदमस्ति सः शब्दः नैयनिकस्यैव अग्निहोत्रस्य वाचकः शब्दः। अत्र तु गौणः अग्नये होत्रम् इत्येवं प्रवृत्तिनिमित्त संभवात्। मासाग्निहोत्रस्य तु अग्निदेवताकत्वावगमात् नित्याग्निहोत्र सादृश्य विधित्सया अत्र शब्दः प्रयुज्यते। मासमग्निहोत्रं यावज्जीवम् अग्निहोत्रं जुहोति इति अग्निहोत्र कर्म अस्ति, मास अस्ति, तस्मात् एवञ्च नित्याग्निहोत्र धर्मातिदेशोऽयं मासमग्निहोत्रं जुहोति इत्यत्रापि स्वीकर्तव्यः इति नाम सादृश्यात् तत्रापि अतिदेशः क्रियते, नामातिदेशः इति। एवं अतिदेशस्य अवान्तरप्रकाराः पुनः भवन्ति। नामातिदेशः, वचनातिदेशः, नामातिदेशस्यापि पुनः यौगिकम्, आतिदेशिकम्, चोदनासामान्यातिदेशः, आश्रयातिदेशः, स्थानापत्यतिदेशः इति भवति। वचनातिदेशस्यापि प्रत्यक्षश्रुत वचनातिदेशः, आनुमानिक वचनातिदेशः इति बहवः भेदाः भवन्ति। एतेषु सत्स्वपि भेदेषु तत्र कञ्चन लघु अंशम् अहं प्रदर्शयितुम् इच्छामि। विशेषातिदेशः इमे विषयाः सामान्यातिदेशे उपस्थिताः भवन्ति। यदा विशेषातिदेशः अस्माभिर्निरूप्यते तदानीं कथं धर्मातिदेशः क्रियते इति एकम् उदाहरणम् अहम् अत्र उपस्थापयितुम् इच्छामि। मासाभ्यां स्वर्गकामो यजेत इत्यत्र दर्शपूर्णमासाभ्याम् इति द्विवचनं, तृतीया द्विवचनं श्रूयते। अत्र दर्शे त्रयः प्रधानयागाः भवन्ति, पौर्णमास्यां त्रयः प्रधानयागाः भवन्ति। त्रयाणाम् एकः समुदायः दार्शिकानां, पौर्णमासीगतानाम् एकः समुदायः। अतः अत्र विद्यमानानां त्रयाणाम् एकः समुदायः। ताभ्यां समुदायाभ्याम् अस्माभिः फलं प्रति साधनत्वं स्वीक्रियते। दर्शपूर्णमासाभ्याम् इति यदा समुदायद्वयं स्वीक्रियते तदानीमेव अत्र द्विवचनस्य उपपत्तिर्भवति। वस्तुतः तत्र षड् प्रधानयागाः भवन्ति। दर्शे त्रयः प्रधानयागाः, पौर्णमास्यां त्रयः प्रधानयागाः इति। तत्र त्रयाणाम् इदम् एकं त्रिकम् इति। तदानीमेव दर्शपूर्णमासाभ्याम् इति द्वित्वम् उपपद्यते। अयं दर्शपूर्णमास यागः सर्वेषां प्रकृतिर्भवति। वस्तुतः इष्टिः कथ्यते, सर्वासाम् इष्टीनाम् इयं प्रकृतिः इति व्यवहारः वर्तते। तत्र कथं विकृतिषु अतिदेशः कर्तव्यः इति विचारः यदा बुद्धिस्थः जायते भवति तदानीम् एवं तत्र लघु आशंका आक्षेपः क्रियते। अष्टाकपालं निर्वपति इति एकः अवान्तर यागः तत्र उच्यते। अथवा सौर्यं चरुं निर्वपेत् ब्रह्मवर्चस्य कामः इति इष्टिः विकृतिः इति कथ्यते।
अस्यां विकृतौ इदानीं दर्शपूर्णमासाभ्याम् अस्माभिः अङ्गातिदेशः कर्तव्यः। दर्शपूर्णमासप्रकरणे सन्ति 6 प्रधानयागाः। तेभ्यः 6भ्यः अपि प्रधानयागेभ्यः अंगानाम् अतिदेशः विकृतौ कर्तव्यः उत अत्यन्तं सादृश्यं येन प्रधानकर्मणा सह भवति ततः अंगानाम् अतिदेशः कर्तव्यो वा इति विशेषातिदेशप्रसंगे अयं विषयः उपस्थापितः। वस्तुतः सर्वे प्रधान संज्ञा विशिष्टाः भवन्ति दर्शपूर्णमास प्रकरणस्थाः। तस्मात् सर्वेभ्यः अधिकस्य अधिकं फलं भवतु इति न्यायेन सर्वेभ्यः अंगानाम् अतिदेशः भवतु इति काचन शंका तु जायते। तथापि यावन्तः तत्र धर्माः अतिदिश्यन्तां विकृतिः अपेक्षितानामेव अंगानां तत्र स्वीकारं करोति न तु उपदिष्टानां सर्वेषामपि। अतएव अतिदेशः खलेकपोत न्यायेन भवति इत्युच्यते। प्रकृतितः सर्वाण्यपि अंगानि विकृतौ अतिदिश्यन्ते। प्रकृतिवद् विकृतिः कर्तव्या इति यदा नियमः अस्माभिः आश्रियते प्रकृतौ विद्यमानाः सर्वेपि अंगजाताः सर्वेपि तत्र विद्यन्ताः प्रकृतिं प्रविशन्ति कलेकपोतन्यायेन। परन्तु विकृतौ अपि कानिचन अंगानि उपदिष्टानि भवन्ति। यान्यंगानि उपदिष्टानि तेषां तु विकृतावेव उपशान्ता पुनः तेषाम् आकांक्षा न भवति। अनुपदिष्टानि तेषामेव आकांक्षा भवति इति कारणात् प्रकृतितः तान्येव करोति प्रकृतिः। तस्मात् उपस्थितानां सर्वेषामपि अनुष्ठानं विकृतौ भवेत् इति नास्ति नियमः आकांक्षायाः अभावात्। वस्तुतः प्रकृतौ तानि चरितार्थानि तेषां वैयर्थ्यौ उपस्थितानाम् अंगानाम् अनुष्ठानं न क्रियते चेदपि तेषां वैयर्थ्यं भवति इति तु शंका न समीचीना। कर्तुं न शक्यते। तेषां तत्र उपकारसिद्धिः प्रकृतौ अस्ति। अतएव येषाम् अंगानाम् आकांक्षा अस्ति तान्यंगान्येव विकृतिः गृह्णाति। इदानीं प्रकृतिविकृतिनिश्चयः कथं क्रियते इति विशेषातिदेशे अयं विचारः भवति। तत्र इदम् एकम् अधिकरणं तत्र निरूपितमस्ति। तत् अहं भवतां पुरः उपस्थापयामि। दर्शपूर्णमासयोः आग्नेयम् अष्टाकपालं निरूपति इत्यत्र तद्धितोक्त्या देवता निर्देशः एकदेवता योगित्वम् औषधद्रव्यकत्वं निर्वापः इत्येतानि आग्नेययाग संबंधितया श्रूयमाणत्वात् आग्नेयलिंगानि। आग्नेयलिंगानि नाम आग्नेय गमकानि एतानि भवन्ति। आग्नेयम् अष्टाकपालं निरूपति इति प्रधानवाक्यं तत्र तद्धितेन अग्निः देवता अस्य हविषः इति देवता संबंधा तद्धितेन देवता निर्देशः भवति। एवं अष्टाकपालं निरूपति इत्यनेन अष्टाकपालम् अष्टसु कपालेषु संस्कृतः पुरोडाशः इति तस्य व्युत्पत्त्या औषध द्रव्यकत्वम् अत्र लभ्यते। तस्मात् एतादृशलिङ्गानि आग्नेये एव भवन्ति। यदा सौर्यं चरुं निरूपेत् इत्यत्रापि एतान्येव लिङ्गानि उपलभ्यन्ते। तेषाम् आग्नेयधर्मादिदेशः नियन्तुं नास्ति। कुतः तेषाम् अशब्दरूपत्वेन शब्दैकसमधिगम्य अर्थे प्रामाण्य अयोगा। तस्मात् अतिदेशः कुतः इति आक्षेपः क्रियते।
लिंगस्मानित उपकार सहितमेव सौर्यागम तच्छब्दः विदधाति तथा सति लिंगस्य प्रणाढ्या सामर्थ्यात् तत्र इमे दृश्यन्ते इति निर्णयः क्रियते। इदानीम् इदमेव अत्र लिंगं भवति। सौर्यं चरुं निर्वपेत् ब्रह्मवर्चसकामः इति यदा अस्माभिः वाक्यम् अवलोक्यते तत्र इति कर्तव्यताकांक्षायां यदा अंगाकांक्षायाः आकांक्षा जायते तदानीं प्रकृतितः सा गृह्णाति विकृतिः। तदानीं प्रकृतितः सर्वेभ्यः अपि यागेभ्यः अंगानाम् अतिदेशः न भवति। अत्यन्तं सादृश्यं सौर्येष्टिः प्रधानेषु कर्मणा सह अत्यन्तं सादृश्यं बिभर्ति। ततः एव अंगानाम् अतिदेशः इति विशेषातिदेशः तत्र प्रमाणं भवति। एवं यथा अंगानाम् अतिदेशः भवति तदानीं तद्वदेव इतरेषामपि भवति वा इति चेत् फलादीनां तत्र अतिदेशः निराक्रियते। फलम् एवं नियमः अपि च भोक्तारः एतेषां तु अतिदेशः न भवति। अभावात् अतिदेशस्तु आकांक्षायां सत्यामेव भवति। यदा आकांक्षा भवति तदानीमेव अतिदेशः, आकांक्षायाः अभावे अतिदेशः न भवति। प्रकृतिविकृति निर्णयः क्रियते अथवा प्रकृतिविकृति निर्णयानन्तरं प्रकृतितः अंगानाम् अतिदेशः यदा भवति तदानीं द्रव्यसादृश्यमपि अस्ति, देवतासादृश्यमपि अस्ति। तत्र द्रव्यसादृश्यं बलीयः उत देवतासादृश्यं बलीयः इति सन्देहे हविर्देवतयोः सन्निपाते हविस्सामान्यस्य बलीयस्त्वं द्रव्यसादृश्यस्य प्राबल्यं तत्रापि प्रदर्शितम्। एवं अलौकिक प्रमाणत्वेन परिगणितः सन् धर्मप्रमा जनने अत्यन्तं प्रसिद्धं स्थानं बिभर्ति। विशिष्य यदा कर्मानुष्ठानम् अस्माभिः क्रियते तदानीम् अंगानुष्ठानवेलायाम् इतरत्र बहुत्र च इदं प्रमाणम् अत्यन्तम् उपकारकं भवति। एतादृश अतिदेशनिरूपणार्थम् उपमानप्रमाणमपि अत्यन्तम् उपकारकं भवति इति उपमानप्रमाणमपि अस्माभिः अभ्युपगतम्। तादृश सादृश्यरूप लिंगात् अतिदेशः अस्माभिः क्रियते। प्रकृतिवद् विकृतिः कर्तव्या इति अयम् अतिदेशाख्यः मीमांसासम्मतः विषयः यथामति यथाकालं मया अत्र उपस्थापितः। एतदर्थं भूयो भूयः अस्माभिः वन्द्याः भवन्ति त्रिपाठी महाभागाः आचार्याः, कार्यक्रमस्यास्य मुख्याः संयोजकाः। तेभ्यः आगेभ्यः भूयो भूयः हार्दिकं मम धन्यवादान् समर्प्य भवद्भ्यः सर्वेभ्यः श्रोतृभ्यः शोधविद्वद्भ्यः मदीयान् धन्यवादान् आविष्कृत्य अत्रैव उपसंहरामि। धन्यवादाः।